कोटिवारेण जपेत् सङ्कलितं हि तत्। लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितम् तद्वज्जपादिकं कुर्यात् एतत् सङ्कलितं शुभम्। सर्वान् कामानवाप्नोति ह्यादिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्रैतत् पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं तत्र न जायते। लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयम्। सर्वदा सर्वदा नित्यं गोयेत् साधयेत् सुधीः। गोपनात् साधनाल्लोके धन्यो भवति निश्चितम्। इति अथर्वणरहस्ये उत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णम्। ॐ श्रीमहालक्ष्म्यै नमः। अस्य श्रीलक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः, अनुष्टुपादिनानाछन्दांसि, आद्यादिश्रीमहालक्ष्मीर्देवता, श्रीं बीजं, ह्रीं शक्तिः, ऐं कीलकं, श्रीमहालक्ष्मी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। हस्तद्वयेन कमले धारयन्तीं स्वलीलया हारनूपुरसंयुक्तां लक्ष्मीं देवीं विचिन्तये। पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तां गजान्वितां लक्ष्मीं ध्यायेत मन्त्रेण स भवेत् पृथिवीपतिः। मातुलिङ्गं गदां खेटं पानपात्रं च बिभ्रतीं नागं लिङ्गं च योनिं च बिभ्रतीं नृपमूर्धनि। वन्दे लक्ष्मीं परशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मे ददानाम् आद्यां शक्तिं सकलजननीं विष्णुवामाङ्कसंस्थाम्। ॐ महालक्ष्म्यै नमः। श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलावाप्ति साधनैकसुखावहं। स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरी। समस्तसम्पत्सुखदां महाश्रियं समस्तसौभाग्यकरीं महाश्रियं समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियम्। विज्ञानसम्पत्सुखदां सनातनीं विचित्रवाग्भूतिकरीं मनोहराम् अनन्तसौभाग्यसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रियाम्। समस्तभूतान्तरसंस्थिता त्वं समस्तभूतेश्वरि विश्वरूपे तन्नास्ति यत्त्वद्व्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्रीः। दारिद्र्यदुःखौगतमोपहन्त्री त्वत्पादपद्मं मयि सन्निधत्स्व। दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मां श्रीः। अम्बा प्रसीद करुणासुधयार्द्रदृष्ट्या मां त्वत्कृपाद्रविणगेहमिमं कुरुष्व। आलोकय प्रणतहृद्गतशोकहन्त्री त्वत्पादपद्मयुगलं प्रणमाम्यहं श्रीः। शान्त्यै नमोऽस्तु शरणागतरक्षणायै कान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै क्षान्त्यै नमोऽस्तु दुरितक्षयकारणायै धात्र्यै नमोऽस्तु धनधान्यसमृद्धिदायै शक्त्यै नमोऽस्तु शशिशेखरसंस्तुतायै रत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सुरसिद्धसुपूजितायै धृत्यै नमोऽस्त्वमितदुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै दान्त्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। सुतीव्रदारिद्र्यविदुःखहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै। जयतु जयतु लक्ष्मीर्लक्ष्मणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसत्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः। जयतु जयतु देवी देवसङ्गाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मलज्ञानवेद्या जयतु जयतु सत्या सर्वभूतान्तरस्था। जयतु जयतु रम्या रत्नगर्भान्तरस्था।